दशकं 10 सृष्टिभेदः वैकुण्ठवर्तितफलोदभवत्प्रसादाद् अम्बोजयो निरसृजत् किल जीवदेहान् स्तास्तूनि भूरुहमयानि तदादिरस्सां जातिर्मनुष्यनिवहानभिदेवभेदान् मिथ्याग्रहास्मि मदिरागविकोपभीतिः आज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामदामसपदार्थविधानदुः देने त्वदीयचरणस्मरणं विशुद्ध्यै दावत्ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं सनत्कुमारं ससनत्कुमारं दावत्ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं ससनत्कुमारं दे सृष्टिकर्मणि तु तेन न युज्यमानाः त्वत्पादभक्तिरसिका जगृहूर्नवाणीम् तावत्प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमत्यदो जनिमृडो भवदेकदेशगा नामानि मे गुरुपदानि सखा विरिञ्चेदि आदौ रुरोध किल तेन सरुद्रनामा एकादशाक्वयदया सविभिन्नरूपं रुद्रं विदाय दयिता वनिता सदत्वा तावत्यदत्तचपदानि भवत्प्रनुन्नः प्रागप्रजाविरसनाय ससादरं तं रुद्राभिसृष्टभयदाकृतिरुत्सरङ्ग सम्पूर्यमानभुवनत्रयभीतसेता मामा प्रजासृतजभस्सरमङ्गलायेति आसष्टदं कमलपूर्ववदीरिदात्मा दस्यादसर्गरसिगस्य मरीचिरद्रीः तत्राङ्गिराक्रतुमुनिपुलगपुलस्त्यै अङ्गादजायद भृगुः स वसिष्ठदक्षौ श्रीनारदः स भगवन् भवदङ्कृदासक दस्यादसर्गरसिगस्य मरीचिरद्रीः तत्राङ्गिराक्रतुमुनिपुलगपुलस्त्यैः अङ्गादजायद भृगुः स वसिष्ठदक्षौ श्रीनारदः स भगवन् भवदङ्कृदासक धर्मादिकानभिसृजन्नत कर्दमं स वाणीं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वत्पोदितैः स नः दक्ष मुखैस्तनूजैः उद्बोधितः स विररामदमो विमुञ्चन् वेदान् पुराणनिवगानभिसर्वविद्याः कुर्वन् निजानगणना च सदुराणनोऽसौ पुत्रेषु देषु विनिधाय ससर्गवृद्धि अभ्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुवायमदते हमजो विभज्य श्रीपुंसभावमभजन्मनुदत्वदुभ्यां दाभ्यां समानुषकुलानि विवर्तयं स्वं गोविन्दमारुतपुरे स निरुन्तिरोगान् जानन्दुवायमदते हमजो विभज्य श्रीपुंसभावमभजन्मनुदत्वदुभ्यां दाभ्यां समानुषकुलानि विवर्तयं स्वं गोविन्दमारुतपुरे स निरुन्तिरोगान् नारायण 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 नारायण
அப்பனே நாராயணா. எல்லாரும் கேளுங்கோ, சப்ஸ்கிரைப் பண்ணுங்கோ.